अस्तु इदानीं भवद्भिः तत्र पञ्चेन्द्रियार्थम् अधकः इति भवति चेत् यथा सुखार्थं लिप्सुः भवति तत्र प्रयोजनं सुखं भवति अत्र तथा नास्ति एवं साक्षात् कुर्मः पञ्चेन्द्रियाणाम् अर्थः पञ्चेन्द्रियार्थः भोग्यरूपः अर्थः तम् इदानीं षष्ठी कर्तृकर्मणोः कृते षष्ठी नास्ति तद्द्रष्टव्यं न लोकाव्यय निष्ठा खलब्धत्रिणाम् इति सूत्रेण तत्प्रवाद्य किञ्चित् तत्र द्रष्टव्यं तम् अर्थम् अदक इति यतोहि नान्यः पन्था विद्यते यनाय आगच्छ इदानीं तत्र पञ्चेन्द्रियार्थम् अदकः तु न कर्तुं शक्नुमः पुनः पञ्चेन्द्रियार्थानां पञ्चेन्द्रियार्थेषु यः मदः इदानीम् अवग्रहः नास्ति चेत् तत्र किञ्चित् तत्र भवति वा पुनः पुनः एकस्यां तत्र पाण्डुलिप्यां पञ्चेन्द्रियास्व स्वकारः अस्ति स्व तत्र अवग्रहो नास्ति चेत् तर्हि मद कोप रतापनाशः तादृशमेव किञ्चित् स्यात् अथवा मदकापरताप नहीं का इति न भविष्यति ओकारः तु अस्ति एव केवलम् अवग्रहं न स्वीकुर्मश्चेत् तत्र मद कोपः पुनरुक्ति मास्तु तादृकपदानामेव समासे अर्थः अस्ति परन्तु तस्य अर्थः तु भिन्नः एव खलु तदस्ति परं स एव अर्थः अत्र तादृशः एव कदाचित् अर्थः नै अवग्रह कल्पना मास्तु परं च तत् तापः परतापः इति सम्यक् अर्थः अदत् शब्देन क प्रत्ययं कुर्मश्चेत् किं भवति यथा एषकः तथैव अदतः भवति वा एतत् शब्देन क प्रत्ययं कुर्मः क स्वार्थे क प्रत्ययं तर्हि एषकः करोति इति कः न भवति खलु स्वार्थे क प्रत्ययं कुर्मः तदा एषकः भवति मदशब्दात् स्वार्थे क शब्देन अदकः इति अदकः नाम एषः एवं अयं भगवान् पञ्चेन्द्रियार्थम् अपरतापनाश एवं किमपि यदि पाठभेदं स्वीकुर्मश्चेत् तत्र चिन्तयन्तु पञ्चेन्द्रियास्व पञ्चेन्द्रियास्व स्व स्व पञ्चेन्द्रियास्व मदकोपर तापनाश अस्तु अस्तु पञ्चेन्द्रियास्व मद अस्व करणीयं तदा पञ्चेन्द्रिय अस्व दन्त्य दन्त्य सकारः वा एवं तर्हि अस्व पुनः पञ्चेन्द्रियास्व मदिको मदिको अस्ति मदको नास्ति मदिको पञ्चेन्द्रियास्व मदिको पञ्चेन्द्रियास्व मदिको परतापनाश पुनः विसर्गः नास्ति पञ्चेन्द्रियास्व मदिको
मदिको अस्तु एतां पंक्तिम् अनन्तरं चिन्तयामः तथा कुर्मः किञ्चित् मार्गम् अवाप्नुमश्चेत् कालापेक्षिणी इयं पंक्ति भवतु अग्रे अग्रे तु सामान्यं पद्मप्रभः दिशतु मे दिशतु वदतु अग्रे पद्मप्रभः मे कमलां दिशतु केषां कमलां कमलां नाम लक्ष्मी अथवा शोभां तर्हि केषां शोभां तर्हि मुक्तात्मनां वराणां मुक्तात्मनां कमलां पुनश्च विगतशोकमलाम्बराणां वराणां मुक्तात्मनां कमलां मलाम्बराणि विगत शोकमलाम्बराणि पुनः विगतानि शोकमलाम्बराणि यस्मात् यैस्तेषां भवति वा सोरि येभ्यस्तेषां मुक्तात्मनां वराणां मुक्तात्मनां कमलां दिशतु कमलामित्यत्र धर्मे आक्षेपः नाम लक्षणः अत्र यत् प्रसूतः अर्थः तदपि वयं पश्यामः एतस्य यत् मदहर्षे धातु धातोः तत्र कृतमस्ति यत् हर्षं जनयति इति मदहर्षे मत्तः अस्ति उन्मत्तः तत्रापि मदनतु मदशब्दस्य हर्षः अपि अर्थः हर्षः एव मदहर्षे धातु एव अस्ति मत्त शब्दः अस्ति तत्र मद् धातु अस्ति हर्षे मदहर्षे धातोः तत्र निश्चितः एवं परन्तु हर्षं जनयति मदं करोति इति वा हा परन्तु मादकः न भविष्यति मदकः भवति वा अहं प्रस्तुतार्थं यत् अनुवादकेन दत्तः अर्थः तदेव तत्र आदिवृद्धिः भवति मादकः इति भवति परन्तु वुन् कर्तरि वुन् अपि भवति तत् सम्भवति चेत् मदकः भविष्यति परन्तु अर्थः तत्र सिद्ध्यति यत् पञ्चेन्द्रियाणां ये अर्थाः तेषां कृते हर्षं जनयति इत्युक्ते सांसारिक सुखं यः प्रददाति परन्तु प्रस्तुते तावान् अर्थः तथा रुचिपथं वदामि तत्र उन्माद अर्थे अपि मदयति इत्यत्र यद् वदामः तत्रापि मदं करोति इत्यत्र वुन् भवति चेत् मदकः सम्भवति खलु कश्चित् वैराग्यं लिप्सुः यः मुक्तात्मनां श्रियम् अभिवाञ्छति सः पञ्चेन्द्रियार्थविषयाभिलाषी कथं स्यात् इति विरोधः कश्चित् भवति तथार्थकरणे तथैव अतः अर्थान्तरं चिन्तयामः वस्तुतः अत एव तत्र अर्थान्तरं चिन्तयामः तत्तु सिद्ध्यति एव सांसारिक सुखप्रदायकः एतत्तु सिद्ध्यति तत्र सिद्ध्यति परन्तु सः अर्थः उचितं न प्रतिभाति अस्तु पङ्क्तिमिमाम् अनन्तरं तदेव विचारयिष्यामः अग्रे कुर्मः एतस्य विषये चिन्तयामः अद्य इतोपि एकं कृत्वा कर्तुं शक्नुमः आम् एकम् इतोपि कुर्मः अद्य ये त्वां नमन्ति विनयेन महीन भोगा
श्रीमत्सु पार्श्वविनयेन महीन भोगा ते भक्त भव्य सुरलोक विमान माया ईशा भवन्ति सुरलोक विमान माया। श्रीमत् सुपार्श्व, हे श्री सुपार्श्व, श्री संयुक्त सुपार्श्वनाथ भगवान, श्रीमत् सुपार्श्व, श्रीमत् सुपार्श्व पुनश्च भक्त भव्य सुरलोक इत्यपि संबोधनं पदं, भक्त भव्य सुरलोक, भव्य भव्याः ते सुराः, भव्यसुराः तेषां लोकः भव्यसुराः लोकः, भक्तः नाम पूजितः भव्यसुरलोकैः यः। समीचीनं वा? नैव। यदि सुराणां लोकः सुरलोकः, अथवा पुनः प्रथमं भव्याः च ते सुराः भव्यसुराः, भव्यसुराणां लोकाः भव्यसुरलोकः, भक्तः नाम पूजितः भव्यसुरलोकैः यः, सः भक्त भव्यसुरलोकः। नैव नैव, समानाधिकरणम् अपेक्षते। पूर्वं निर्माय भक्तश्च असौ भव्यसुरलोकः यस्य, भक्तः असौ नै नाम भक्तः भव्यसुरलोकः यस्य, भव्यसुरलोकः अस्तु तथापि सम्यक् अस्ति, भक्तः भव्यसुरलोकः यस्य तत् सम्बोधने पुनः एकवारं, नाम सुराणां लोकः सुरलोकः, भव्यश्च असौ सुरलोकः, अथवा भव्याः ये च इमे सुराः भव्यसुराः, भव्यसुराणां लोकः, उभयथा अपि कर्तुं शक्यते। तर्हि भव्यसुरलोकः यः वर्तते सः भक्तः वर्तते एतेषाम्, अतः भक्तः भव्यसुरलोकः यस्य, तादृशः सुपार्श्वनाथ भगवान्। ये त्वां नमन्ति विनयेन, ये जनाः त्वां भगवन्तं विनयेन नमन्ति, के नमन्ति इत्युक्तौ महीनभोगाः, महीगाः नभोगाः च जलचराः नभच, क्षम्यतां, फलचराः नभचराः, ये एवं नाम तिर्यग्गतिस्थाः, मनुष्यगतिस्थाः, देवगतिस्थाः, तत्र समवशरणम् आगत्य अपि नमन्ति, तस्मादेव तत्र महीनभोगाः इति उक्तम्, अथवा सर्वे नमन्ति इत्यत्र अपि महीनभोगाः वर्तुं शक्यते, यतोहि नारकाः न आगच्छन्ति परं साक्षान्न नमन्ति। स्वीकुर्मः नारकानपि, यदि समवशरणं न तत्र कल्पयामश्चेत् नारकी जनाः अपि तत्र नमन्ति एव, नमनाय तत्र अवसरः न लभ्यते खलु। भवतु, पृथ्वीग्रहणे अपि तत्र बिलग्रहणं न सम्भवति, चक्रवर्तिनः पुनश्च देवाः। ये त्वां नमन्ति, इदानीं कीदृशं त्वां तर्हि विनयेन महीनभोगाः इति अस्ति, तत्र विनयेन अहीनभोगाः, तर्हि अहीनभोगाः इति महीनभोगाः इत्यस्य विशेषणम्, अथवा ये इत्यस्य विशेषणं, विनयेन इति त्वाम् इत्यस्य विशेषणं, नाम उत्कृष्टभोगः येषां ते अहीनभोगः, अहीनभोगः इति स्पष्टं, विनयेन इत्यस्य अर्थः तिष्ठति तावान्
नैक भोगान् आप्तवन्तः इति अस्तु अस्तु अनेक भोगाः अस्तु विनयेनम् नय इन इन इत्युक्ते स्वामी आम् तर्हि विविध विविध नयानां यः स्वामी सः विनयेनः तं विनयेनं त्वां ये नमन्ति ते विमानमायाः ते तर्हि विमानमाया इत्युक्तौ विमानाः विमायाः च विगते मानमाये येभ्यस्ते बहुवचने अपि मानमायाः सर्वाः अपि विगताः अस्तु विमानमायाः ते ईशाः भवन्ति पुनश्च कीदृशाः भवन्ति इत्युक्तौ सुरलो पञ्चेन्द्रियाश्व श्व है पञ्चेन्द्रियाश्व अश्व होता है मदिकः कः नीच दिया है ना फुटनोट पञ्चेन्द्रियाश्व दमकः अश्व इत्युक्ते घोड़े उन घोड़ों को नाम एयं तु सरलः एषः भिन्नः पाठः अत्र स्व स्व मदिकः मदिकः इति पाठः आसीत् नास्ति परम् अत्र यः पाठः अस्ति अन्यः पाठः तत्र अस्ति पञ्चेन्द्रियाश्व दमकः अर्थात् पञ्चेन्द्रियाणि तन्नाम अश्व अश्वरूपाणि यानि पञ्चेन्द्रियाणि सन्ति तेषां ये अश्व सन्ति तेषां दमयिता दमकः परन्तु पञ्चेन्द्रियाणाम् अश्वेन उपमा प्रसिद्ध अस्त उपरसत्म अस्ति आत्मा रथिन विद्धि सादृश्यधर्म कम तदेव चापल्यं यथा अश्वाः विहिताः सन्तः विषयेषु अथवा विषयमार्गेषु यथा अश्वाः परापतन्ति तथैव अस्माकम् इन्द्रियाणि अनियन्त्रितानि सन्ति विषयेषु भृशं गच्छन्ति अतः तेषां दमयिता अस्माकं कश्चित् कल्पनी यथा तत्र तेषां तत्र संयमाय नेत्रयोः किञ्चित् युज्यते कश्चन नियन्ता कश्चित् कश्चित् नियन्ता अपेक्षते तथैव अत्र भगवान् तेषाम् इन्द्रियरूपाणाम् अश्वानां नियन्ता भवतु तर्हि ते विमानमायाः ईशाः भवन्ति कस्याः ईशा भवन्ति इत्युक्तौ सुरलोकविमानमायाः सुरलोकाना सुरलोकविमानानां या मा नाम लक्ष्मी तस्याः मायाः लोक ईशाः स्वामिनः भवन्ति विमानरूपी माया मायाः भवतु अथवा विमानमेव माया विमानस्य माया परन्तु तदा कथं कुर्मः बहुव्रीहि समास बहुव्रीहि न सम्भवति वा यतः तत्र ते न माया भवितुम् अर्हति कस्याः ईशा इत्युक्तौ विमानमायाः ईशा मा तद् समीचीनमस्ति नैनि यतो हि विमान ईशाः सर्वे न भवन्ति खलु ये ये भगवन्तं नमन्ति तेषां सर्वेषां कृते तावती माया दुष्करा वा तदेव अस्तु स्वर्गस्य लक्ष्मी ते प्राप्नुवन्ति ये त्वां विनयेन नमन्ति तो तत्र स्वर्गलक्ष्म्याः ईशाः सर्वे न भवन्ति खलु परन्तु एकस्मिन् विमाने असंख्या देवाः भवन्ति खलु तत्र एकः एव ईशः भवति ईशः इत्युक्ते स्वामिनः तदेव एकः एव स्वामी भवति तत्र हरि विमानानां मा अस्ति खलु एकस्य विमानस्य अयि भोः पश्यतु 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 शृणोतु मन्थन शृणोतु शृणोतु अत्र वयं संसारे वर्तमानाः जनाः स्त्रीशाः भवामः खलु स्त्रीशाः स्त्रियः ईशा भवामः खलु
तर्हि एक एव एषः नाम एकस्याः एक एव एषः परं सर्वेभ्यः स्त्रीषत्वं बाधितं वा तर्हि इदानीम् तत्र स्त्रीपदं परित्यज्य अन्यत् पदं वच्मि वयं देशेषाः भवेम वा देशेषः नाम प्रशासकत्वेन न स्मः तथा नास्ति एकः एकस्य देशस्य पुनश्च अन्यः अपरस्य देशस्य एवं देशेषः भवेम वा उपाधिकम् अवश्यम् औपाधिकं देशत्वं तु न बाधितं न अस्तु कश्चित् समग्र देशे सह कश्चित् गृहे गृहपरिमितः यावान् देशः तस्यैषः सा उपाधिः नास्ति भोः सा उपाधिः नास्ति नाम अयं देशेषः अभूत् इति मन्दिरप्राङ्गणस्य कश्चन देशः देशविशेषस्य एषः लक्ष्मी काचित् लक्ष्मी अस्ति शोभा अस्ति तस्य अहम् ईशः समुदाये न न भवितुम् अर्हति इति नास्ति परन्तु तथापि यदपि फलं भवति भक्तेः तत्र सर्वोत्कृष्टं सांसारिकं फलं तदेव अस्ति जनाः अन्यत् किमपि भवितुं शक्नुवन्ति परन्तु तत्र सुरलोक पुनश्च विमानानि अपि बहूनि भवन्ति तथा तु एतद् नास्ति स्वामिनः भवति अस्माकमपि स्तोत्रकाव्येषु बहुधा एतदायाति यत् ये खलु त्वां प्रार्थयन्ति अथवा प्रार्थयन्ति ते नाम अर्थेन लक्ष्मी सह भवन्ति विष्णु के पास तो एक लक्ष्मी है लेकिन उन सबके पास लक्ष्मियाँ होती जो आपका भजन करते हैं तर्हि सर्वेषां स्त्रीषत्वं न बाधितं तथा शोभा सम्पन्नास्तु सर्वे भवन्ति एव विमानस्य या मा अस्ति शोभा लक्ष्मी तस्य योग तस्याः योगस्तु सर्वेषु भवत्येव शोभा सम्पन्नाः सर्वे भवन्ति तत्र शोभा सम्पन्नाः स्युः परन् ईशाः न भवितुम् अर्हन्ति ईशाः ईश शब्दे अस्ति पुनः देवेभ्यः तत्र विमानमायाः विशेषणं भवति वा देवों की पदवी पाने वाले ईश होते हैं एवं लिखितमस्ति नहीं अहम तत्र विमानमायाः इति उक्तं खलु देवेभ्यः उक्तं वा ते विमानमायाः अथवा ते देवेभ्यः उक्तं ते अहीन भोगाः ये त्वां नमन्ति ते अहीन भोगाः ईशाः भवन्ति नहीं ते विमानमायाः तर्हि विमानमायाः अत्र उद्देश्य अस्ति अथवा विधेये अस्ति तद् चिन्तयामि ते विमानमायाः भवन्ति ते सुरलोक विमानमायाः जनाः अरे ते सुरलोक विमानमायाः षष्ठन्तं पदं वर्तते हा हा तर्हि मायाः ईशाः जनाः विमानमायाः भवन्ति नाम कषायानाम् अभावं कुर्वन्ति यतो हि त्वन्नमनेन किं किं नाम कः लाभः इति पूर्वमेवं कृतं यत् परन्तु एवं कर्तुं शक्नुमः यत् ते सुरलोकविमानमायाः ईशाः विमानमायाः हा उद्देश्य विदेवालं यदि प्रतिपादयति हा तदेव गरीयान् गरीयन् गरीयदेतत् फलमस्ति खलु ईश्वरनमनेन विमानमायाः भवन्ति एतद् महीयत् फलमस्ति ये नाम हिन्द्यामपि ये श्रोतारः वर्तन्ते कि वो सुरलोकों की विमानों की माँ मतलब लक्ष्मी के जो ईश है वे लोग विमानमायाः बन जाते हैं पहले ये अर्थ कर रहे थे कि विमान माया ऐसे लोग अहीन भोग ऐसे लोग जो आपकी स्तुति करते हैं वो सुरलोक की विमानों की माँ के ईश बन जाते हैं तो ईश पद पहले विधेय ले रहे थे अभी लक्ष्मी के ईश बन जाते हैं माँ के ये भी बताए दो फिर साथ में कि माँ शब्द है उसका षष्ठी में माया बना है एवं हमारे साथ पंडित जी भी जुड़े हुए हैं मंथन गुरु जी प्रणाम
अत्यन्तम् आनन्दम् अनुभवामि अत्यन्तम् आनन्दम् अनुभवामि भवतः प्रसादादेव समीचीनम् एवं प्रकारेण एव अस्माकं ये ग्रन्थाः साहित्यिकाः सन्ति तेषाम् अध्ययनं स्वाध्याय अन्वेषणं व्याकरणविधानेन श्लेषार्थस्पष्टीकरणमाध्यमेन अध्ययनं कर्तव्यमेव एतादृशा अध्येतारः दुर्लभा एव आधुनिककाले भवन्तः एवं कुर्वन्ति इति ज्ञात्वा मे मनसि कियत् आनन्दम् आयाति व्यक्तं कर्तुं नैव शक्नोमि समीचीनम् यद्यपि विशिष्टं वर्तते इदं स्तोत्रं तथापि भवन्तः यथा प्रयासं कुर्वन्ति तत्सर्वम् अनुमोदनाय एव अहं संस्कृतं तथा वक्तुं न पारयामि यथा भवन्तः वदन्ति मत्कृते अभ्यासो न वर्तते अशुद्धः भवे भवेयु तथापि भवन्तस्तु गौरवभूताः सन्ति अस्माकं कृते भवन्तस्तु गौरवभूताः सन्ति अन्यत् किं वच्मि एवमेव प्रकारेण स्वाध्यायं कुर्वन्तु अहमपि यदा अवकाशः स्यात् तदा लाभान्वितो भविष्यामि अत्यन्तम् आनन्दम् बहुत अच्छा कर रहे हो महीन माने राजा है महीन महीन शब्द हाँ पर गलत जगह स्पेस लगा है ऐसा कुछ भी हमको लगा क्योंकि विनयनम है ना यहाँ पर अगर महीन अलग अलग लगेगा तो मेरे पास संस्कृत हिंदी कोश है तो मैं शब्दों को देखते जा रहा हूँ थोड़ा थोड़ा कोशिश कर रहा हूँ बराबर तो एक महीन महीन का अर्थ राजा भी कर रहा है महीका स्वामी ऐसे कर रखा है पर ऐसे ही जो ऊपर वाला श्लोक था ना छठा जी छठे श्लोक में बस मुझे इतना सा संदेह हुआ कि ये जो आप नाश नाश है या विसर्ग नहीं होता तो शुद्ध होता क्या ऐसा मुझे को संदेह हो रहा है क्योंकि देखो पहली पंक्ति कसायों की चर्चा कर रही है दूसरी पंक्ति में विषयों की चर्चा है और दोनों पंक्तियां विशेषण है पद्म प्रभु का ऐसा मेरी समझ में आ रहा है सुधारना मुझे नहीं ऐसा ही नहीं पद्म प्रभु यहाँ पर प्रथमांत ही होगा था जी फिर वो हाँ तो समीचीनम पद्म प्रभस्य विशेषणम अस्ति प्रथमं विशेषणम अस्ति मोह प्रमाद मद कोप रताप नाशः तो नाशः कथम स्यात् इदं तु संबोधनम अस्ति समीचीनम प्रथमा एक वचनम मोह तो पहले में तो लिया कसाय दूसरे में लिया विषय और आप मदक भी लगा सकते हैं और अदक भी लगा सकते हैं पद्म प्रभो मे कमलाम दिशत बस वाक्य इतना सा है पद्म प्रभो मे कमलाम दिशतु अब कीदृशीम कमलाम दिशतु इसका वर्णन है और कीदृश पद्म प्रभा ऐसा वर्णन है तो कीदृश पद्म प्रभा विषय कसाय से रही विषय कसाय बहुत सारग्राही शब्द है ना बहुत सारे
आत्मा के सारे विकारों को दो शब्दों से समेटा जा सकता है। कसाय में बहुत कुछ आ गया, सारी कसाएं पूरी की पूरी, सारे भाव कर्म आ गए, और बाहर में गे संबंधी पंचेंद्रिय विषय में आ गया। तो ऐसे करके बहुत अच्छा लग रहा था, बहुत आनंद आता है। मुझे समय मिलेगा तब जुड़ूंगा, आज मैं यूनिवर्सिटी से जल्दी आ गया तो सुनने लगा, बहुत आनंद आया मुझे। लेकिन बहुत ही अच्छा, हमको आनंद आया। नहीं बेटा, बहुत करो जरूर, और भी कोई जुड़ना चाहे तो जोड़ो, अपने सबको इसमें जुड़ना चाहिए, और ये बहुत जरूरी काम है। इसी तरह संस्कृत संभाषण करके हम सबके साथ उठने बैठने लायक बनेंगे। हम लोग जो संस्कृत की मुख्य धारा के साथ उठने बैठने की क्षमता नहीं रखते हैं, उसकी वजह से जैन दर्शन का, जैन तत्व ज्ञान का बहुत ह्रास हो रहा है। सबके साथ बैठने की योग्यता आनी चाहिए, और वो योग्यता तभी आएगी जब ये चैन सुखदास जी वगैरह इसीलिए ज्यादा काम कर पाए। हमारे विद्वान बहुत हैं, लेकिन संस्कृत से उसकी बातचीत नहीं करते हैं, प्रतिपादन बराबर। संस्कृत भाषा में कक्षाएं लेनी चाहिए बहुत, और अपने विद्यार्थियों को कम से कम शास्त्री आचार्य सबको तो संस्कृत माध्यम ही नहीं हो पठनीय। केचन साहित्यिका ग्रंथा विरचिता समंत भद्रेण पूज्य पादेन स्तुति विद्या कीदृशी वर्तते, कियंता अलंकारा सन्ति श्लेषा व्याकरण माध्यम लघु तत्व स्फोटम कीदृशः ग्रंथ वर्तते। यदि वयम् यदि अस्माकम् आत्मनि संस्कृतस्य संस्कारा न स्यु तरी तेषाम् अर्थोद्घाटनं भवितुं नैव शक्नोति। बहुत अच्छा, बहुत बहुत बढ़िया, बहुत अच्छा, चलो बहुत बढ़िया। अनन्तधर्मणस्तत्त्वं पश्यन्ति प्रत्यगात्मनः अनेकान्तमयी मूर्ति नित्यमेव प्रकाशता।